पङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकान विकलम् महत्येन शौरिः कथमपि सहस्रेण शिरसां हरसङ्क्षुद्यैनं भजति भसितो भसितोद्धूलनविधिम् विद्यानामन्तस्तिमिरमिरद्वीपनगरी जडानां चैतन्यस्तवकमकरन्दश्रुतिचरी द्राणां चिन्तामणिगुणनिका जन्म जन्मजलधो निमग्ना मुररिपुवराहस्य भवति त्वदन्यपाणिभ्यामभयवरदो भ्या दैवतगणः अमेका नैवासी प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेवनिपुनौ हरिस्त्वामाराध्या प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि शोभमनयत् रोपि त्वां नत्वा प्रतिनयनलेह्येन वपुषा मुहीनामप्यन्तः प्रभवति हि मोहाय महतां धनु पुष्पं मौर्वी मधुकरमयी पञ्चविशिकाः वसन्तः सामन्तो मलयमरुदायो धनरतः तथाप्येक सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गा ते लब्ध्वा जगदिदमनङ्गो विजयते क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा परिणतशरचन्द्रवद